श्री अंजनेय नवरत्नमाला स्तोत्रम भगवान हनुमान जी की महिमा का एक अद्भुत स्तोत्र है। इसमें रामायण के सुंदरकांड के 9 अत्यंत प्रेरणादायक श्लोकों को नवरत्न के रूप में संकलित किया है। प्रत्येक श्लोक हनुमान जी के किसी विशेष गुण का वर्णन करता है। माणिक्यम। ततो रावणनीतायाः सीतायाः शत्रुकर्षणः येष पदमन्वेष्टुं चारणाचरिते पथि। मुत्यम। यस्य त्वेतानि चत्वारि वानरेन्द्र यथा तव स्मृतिर्मतिर्धृतिर्द्राक्ष्यं सकर्मसु न सीदति। प्रवालम। अनिर्वेदः श्रियो मूलम् अनिर्वेदः परं सुखम् अनिर्वेदो हि सततं सर्वार्थेषु प्रवर्तकः। मरकतम। नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यः नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। पुष्यरागम। प्रियान्न संभवेद्दुःखम् अप्रियादधिकं भयं ताभ्यां हि ये वियुज्यन्ते नमस्तेषां महात्मनां। हीरकम। रामः कमलपत्राक्षः सर्वसत्त्वमनोहरः रूपदाक्षिण्यसम्पन्नः प्रसूतो जनकात्मजे। इन्द्रनीलम। जयत्यतिबलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कोसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान शत्रुसैन्यानां निहन्ता मारुतात्मजः। गोमेधिकम्। यद्यस्ति पतिशुश्रूषा यद्यस्ति चरितं तपः यदि वास्त्येकपत्नित्वं शीतो भव हनुमतः। वैडूर्यम्। निवृत्त वनवासं तं त्वया सार्धमरिन्दमम् अभिषिक्तमयोध्यायां क्षिप्रं द्रक्ष्यसि राघवम्। इति श्री अंजनेय नवरत्नमाला स्तोत्रम्।